आश्चर्यमम्ब मदनाभ्युदयावलम्बः। आश्चर्यमम्ब मदनाभ्युदयावलम्बः। कामाक्षि सञ्चलनिरीक्षणविभ्रमस्ते। कामाक्षि सञ्चलनिरीक्षणविभ्रमस्ते। दैर्यं विधूय तनुते हृदि रागबन्धम्। धैर्यं विधूय तनुते हृदि रागबन्धम्। शम्भोस्तदेव विपरीततया मुनीनाम्। शम्भोस्तदेव विपरीततया मुनीनाम्। आश्चर्यमम्ब मदनाभ्युदयावलम्बः। कामाक्षि सञ्चलनिरीक्षणविभ्रमस्ते। धैर्यं विधूय तनुते हृदि रागबन्धम्। शम्भोस्तदेव विपरीततया मुनीनाम्। जन्तोः प्रणमतो जगदीड्यतां च। जन्तोः सकृत् प्रणमतो जगदीड्यतां च। तेजस्वितां च निशितां च मतिं सभायाम्। तेजस्वितां च निशितां च मतिं सभायाम्। कामाक्षि माक्षि गजरीमिव वैखरीं च। कामाक्षि माक्षि कजरीमिव वैखरीं च। लक्ष्मीं च पक्ष्मलयती क्षणवीक्षणं ते। लक्ष्मीं च पक्ष्मलयती क्षणवीक्षणं ते। जन्तोः सकृत् प्रणमतो जगदीड्यतां च। तेजस्वितां च निशितां च मतिं सभायां। कामाक्षि माक्षि कजरीं इव वैखरीं च। लक्ष्मीं च पक्ष्मलयती क्षणवीक्षणं ते। कादम्बिनी किमयतेन जलानुषङ्गम्। कादम्बिनी किमयतेन जलानुषङ्गम्। भृङ्गावली किमुररी कुरुते न पद्मम्। भृङ्गावली किमुररी कुरुते न पद्मम्। किं वा कलिन्दतनया सहतेन भङ्गम्। किं वा कलिन्दतनया सहतेन भङ्गम्। कामाक्षि निश्चयपदं न तवाक्षि लक्ष्मीः। कामाक्षि निश्चयपदं न तवाक्षि लक्ष्मीः। कादम्बिनी किमयतेन जलानुषङ्गम्। भृङ्गावली किमुररी कुरुते न पद्मम्। किं वा कलिन्दतनया सहतेन भङ्गम्। कामाक्षि निश्चयपदं न तवाक्षि लक्ष्मीः। काकोलपावकतृणीकरणेऽपि दक्षः। काकोलपावकतृणीकरणेऽपि दक्षः। कामाक्षि बालकसुधाकरशेखरस्य। कामाक्षि बालकसुधाकरशेखरस्य। अत्यन्तशीतलतमोऽप्यनुपारतं ते। अत्यन्तशीतलतमोऽप्यनुपारतं ते। चित्तं विमोहयति चित्रमयं कटाक्षः। चित्तं विमोहयति चित्रमयं कटाक्षः। काकोलपावकतृणीकरणेऽपि दक्षः। कामाक्षि भालकसुधाकरशेखरस्य अत्यन्तशीतलतमोऽप्यनुपारतं ते चित्तं विमोहयति चित्रमयं कटाक्षः। कार्पण्यपूरपरिभर्धितमम्बमोह कन्दोद्गतं भवमयं विषपादपं मे। कार्पण्यपूरपरिवर्धितमम्बमोह कन्दोद्गतं भवमयं विषपादपं मे। तुङ्गं चिनत्तु तुहिनाद्रिसुते भवत्याः। तुङ्गं चिनत्तु तुहिनाद्रिसुते भवत्याः। काञ्चीपुरीश्वरि कटाक्षकुटारधारा। काञ्चीपुरेश्वरि कटाक्षकुटारधारा। कार्पण्यपूरपरिभर्धितमम्बमोह कन्दोद्गतं भवमयं विषपादपं मे। तुङ्गं चिनत्तु तुहिनाद्रिसुते भवत्याः। काञ्चीपुरेश्वरि कटाक्षकुटारधारा। कामाक्षि घोरभवरोगचिकित्सनार्थं। कामाक्षि घोरभवरोगचिकित्सनार्थम्। अभ्यर्थ्य देशिककटाक्षभिषक्प्रसादात्। अभ्यर्थ्य देशिककटाक्ष अभिषक्प्रसादात्। तत्रापि देवि लभते सुकृती कदाचित्। तत्रापि देवि लभते सुकृती कदाचित्। अन्यस्य दुर्लभमपाङ्गमहौषधं ते। अन्यस्य दुर्लभमपाङ्गमहौषधं ते। कामाक्षि घोरभवरोगचिकित्सनार्थम् अभ्यर्थ्य देशिककटाक्षाभिषक्प्रसादात्। तत्रापि देवि लभते सुकृती कदाचित्। अन्यस्य दुर्लभमपाङ्गमहौषधं ते। कामाक्षि देशिककृपाङ्कुरमाश्रयन्तो। कामाक्षि देशिककृपाङ्कुरमाश्रयन्तो। नानातपोनियमनाशितपाशबन्धाः। नानातपोनियमनाशितपाशबन्धाः। वासालयं तव कटाक्षममुं महान्तो। वासालयं तव कटाक्षममुं महान्तो। लब्ध्वा सुखं समवियो विचरन्ति लोके। लब्ध्वा सुखं समधियो विचरन्ति लोके। कामाक्षि देशिककृपाङ्कुरमाश्रयन्तो। नानातपोनियमनाशितपाशबन्धाः। वासालयं तव कटाक्षममुं महान्तो। लब्ध्वा सुखं समधियो विचरन्ति लोके। साकूतसंलभितसम्भृतमुग्धहासं। साकूतसंलपितसम्भृतमुग्धहासं। व्रीडानुरागसहचारि विलोकनं ते। व्रीडानुरागसहचारि विलोकनं ते। कामाक्षि कामपरिपन्थिनि मारवीर। कामाक्षि कामपरिपन्थिनि मारवीर। साम्राज्य विभ्रमदशां सफलीकरोति। साम्राज्यविभ्रमदशां सफलीकरोति। साकूतसंलपितसंभृतमुग्धहासं व्रीडानुरागसहचारि विलोकनं ते कामाक्षि कामपरिपन्थिनि मारवीर साम्राज्यविभ्रमदशां सफलीकरोति। कामाक्षि विभ्रमबलैकनिधिर्विधाय कामाक्षि विभ्रमबलैकनिधिर्विधाय ब्रूवल्ली चापकुटिलीकृतिमेव चित्रम् ब्रूवल्ली चापकुटिलीकृतिमेव चित्रम् स्वाधीनतां तव निनाय शशाङ्कमौलेः स्वाधीनतां तव निनाय शशाङ्कमौलेः अङ्गार्धराज्यसुकलाभमपाङ्गवीरग अङ्गार्धराज्यसुकलापमपाङ्गवीरः कामाक्षि विभ्रमबलैकनिधिर्विधाय ब्रूवल्ली चापकुटिलीकृतिमेव चित्रम् स्वाधीनतां तव निनाय शशाङ्कमौलेः अङ्गार्धराज्यसुकलाभमपाङ्गवीरग कामाङ्कुरैकनिलयस्तव दृष्टिपातः कामाङ्कुरैकनिलयस्तव दृष्टिपातः कामाक्षि भक्तमनसां प्रदधाति कामान् कामाक्षि भक्तमनसां प्रददाति कामान् रागान्वितस्वयमपि प्रकटीकरोति रागान्वितस्वयमपि प्रकटीकरोति वैराग्यम् एव कथमेष महामुनीनाम् वैराग्यमेव कथमेष महामुनीनाम् कामाङ्कुरैकनिलयस्तव दृष्टिपातः कामाक्षि भक्तमनसां प्रदधाति कामान् रागान्वितस्वयमपि प्रकटीकरोति वैराग्यम् एव कथमेष महामुनीनाम् कालाम्बुवाहनिवहैकलहायते ते कालाम्बुवाहनिवहैर्कलहायते ते कामाक्षि काली मम धेन सदा कटाक्षः कामाक्षि काली मम धेन सदा कटाक्षः चित्रं तथापि नितराममुमेव दृष्ट्वा चित्रं तथापि नितराममुमेव दृष्ट्वा सोत्कण्ठ एव रमति किल नीलकण्ठः सोत्कण्ठ एव रमते किल नीलकण्ठः कालाम्बुवाहनिवहैर्कलहायते ते कामाक्षि काली मम धेन सदा कटाक्षः चित्रं तथापि नितराममुमेव दृष्ट्वा सोत्कण्ठ एव रमते किल नीलकण्ठः कामाक्षि मन्मथरिपुं प्रतिमारताप कामाक्षि मन्मथरिपुं प्रतिमारताप मोहान्धकारजलधागमनेन नृत्यन् मोहान्धकारजलदागमनेन नृत्यन् दुष्कर्म कञ्चुकिकुलं कबलीकरोतु दुष्कर्म कञ्चुकिकुलं कबलीकरोतु। व्यामिश्रं ये च करुचेस्त्वदपाङ्घकेकी। व्यामिश्रमे च करुचेस्त्वदपाङ्गकेकी। कामाक्षि मन्मथरिपुं प्रतिमारताप मोहान्धकारजलधागमनेन नृत्यन् दुष्कर्म कञ्चुकिकुलं कबलीकरोतु व्यामिश्रमे च करुचेस्त्वदपाङ्गकेकी। कामाक्षि मन्मथरिपोः अवलोकनेषु। कामाक्षि मन्मथरिपोः अवलोकनेषु। कान्तं पयोजमिव तावकमक्षिपातम्। कान्तं पयोजमिव तावकमक्षिपातम्। प्रेमाघमो दिवसवद्विकचीकरोति। प्रेमागमो दिवसवद्विकचीकरोति। लज्जाभरो रजनिवन्मुकुलीकरोति। लज्जाभरो रजनिवन्मुकुलीकरोति। कामाक्षि मन्मथरिपोः अवलोकनेषु कान्तं पयोजमिव तावकमक्षिपातम् प्रेमागमो दिवसवद्विकचीकरोति लज्जाभरो रजनिवन्मुकुलीकरोति। मूको विरिञ्चति परं पुरुषः कुरूपः। मूको विरिञ्चति परं पुरुषः कुरूपः। कन्धर्पति धृतशराजति किं पचानः। कन्दर्पति त्रिदशराजति किं पचानः। कामाक्षि केवलम् उपक्रमकाल एव। कामाक्षि केवलमुपक्रमकाल एव। लीलातरङ्गितकटाक्षरुचक्षणं ते। लीलातरङ्गितकटाक्षरुचक्षणं ते। मूको विरिञ्चति परं पुरुषः कुरूपः कन्धर्पति त्रिदशराजति किं पचानः। कामाक्षि केवलम् उपक्रमकाल एव लीलातरङ्गितकटाक्षरुचक्षणं ते। नीलालका मधुकरन्ति मनोज्ञनासा। नीलालका मधुकरन्ति मनोज्ञनासा। मुक्ता रुचः प्रकटकन्धभिसाङ्कुरन्ति। मुक्ता रुचः प्रकटकन्धभिसाङ्कुरन्ति। कारुण्यमम्ब मकरन्दति कामकोटि। कारुण्यमम्ब मकरन्दति कामकोटि। मन्ये ततः कमलमेव विलोचनं ते। मन्ये ततः कमलमेव विलोचनं ते। नीलालका मधुकरन्ति मनोज्ञनासा मुक्ता रुचः प्रकटकन्धभिसाङ्कुरन्ति कारुण्यमम्ब मकरन्धति कामकोटि मन्ये ततः कमलमेव विलोचनं ते। आकाङ्क्ष्यमानफलदानविचक्षणायाः। आकाङ्क्ष्यमानफलदानविचक्षणायाः। कामाक्षि तावककटाक्षककामधेनोः। कामाक्षि तावककटाक्षककामधेनोः। सम्पर्क एव कथमम्ब विमुक्तपाश। सम्पर्क एव कथमम्ब विमुक्तपाश। बन्धास्फुटं धनुपृतः पशुतां त्यजन्ति। बन्धास्फुटं धनुभृतः पशुतां त्यजन्ति। आकाङ्क्ष्यमानफलधानविचक्षणायाः कामाक्षि तावककटाक्षककामधेनोः सम्पर्क एव कथमम्ब विमुक्तपाश बन्धास्फुटं तनुभृतः पशुतां त्यजन्ति। संसारघर्मपरितापजुषां नराणां संसारघर्मपरितापजुषां नराणां कामाक्षि शीतलतराणि तवेक्षितानि। कामाक्षि शीतलतराणि तवेक्षितानि। चन्द्रातपन्ति घनचन्दनकर्धमन्ति। चन्द्रातपन्ति घनचन्दनकर्दमन्ति। मुक्ता गुणन्ति हिमवारि निषेचनन्ति। मुक्ता गुणन्ति हिमवारि निषेचनन्ति। संसारधर्मपरितापजुषां नराणां कामाक्षि शीतलतराणि तवेक्षितानि। चन्द्रातपन्ति घनचन्दनकर्दमन्ति। मुक्ता गुणन्ति हिमवारि निषेचनन्ति। प्रेमाम्बुराशि सततस्थापितानि चित्रम्। प्रेमाम्बुराशि सततस्थापितानि चित्रम्। कामाक्षि तावककटाक्षनिरीक्षणानि। कामाक्षि तावककटाक्षनिरीक्षणानि। सन्दुक्षयन्ति मुहुरिन्धनराशिरीत्या। सन्दुक्षयन्ति मुहुरिन्धनराशिरीत्या। मारध्रुवो मनसि मन्मथचित्रभानुम्। मारध्रुवो मनसि मन्मथचित्रभानुम्। प्रेमाम्बुराशि सततस्थापितानि चित्रम्। कामाक्षि तावककटाक्षनिरीक्षणानि। सन्दुक्षयन्ति मुहुरिन्धनराशिरीत्या। मारध्रुवो मनसि मन्मथचित्रभानुम्। कालाञ्जनप्रतिभटं कमनीयकान्त्या। कालाञ्जनप्रतिभटं कमनीयकान्त्या। कन्दर्पतन्त्रकलया कलितानुभावम्। कन्दर्पतन्त्रकलया कलितानुभावम्। काञ्चीविहाररसिके कलुषार्तिचोरम्। काञ्चीविहाररसिके कलुषार्तिचोरम्। कल्लोलयस्त्वमयि ते करुणाकटाक्षम्। कल्लोलयस्त्वमयि ते करुणाकटाक्षम्। कालाञ्जनप्रतिभटं कमनीयकान्त्या। कन्दर्पतन्त्रकलया कलितानुभावम्। काञ्चीविहाररसिके कलुषार्तिचोरम्। कल्लोलयस्त्वमयि ते करुणाकटाक्षम्। क्रान्तेन मन्मथमधेन विमोह्यमान। क्रान्तेन मन्मथमदेन विमोह्यमान। स्वान्तेन चूततरुमूलगतस्य पुंसः। स्वान्तेन चूततरुमूलगतस्य पुंसः। कान्तेन किञ्चिदवलोक्य लोचनस्य। कान्तेन किञ्चिदवलोकय लोचनस्य। प्रान्तेन मां जननि काञ्चीपुरी विभूषे। प्रान्तेन मां जननि काञ्चीपुरी विभूषे। क्रान्तेन मन्मतमधेन विमोह्यमान स्वान्तेन चूततरुमूलगतस्य पुंसः। कान्तेन किञ्चिदवलोकय लोचनस्य। प्रान्तेन मां जननि काञ्चीपुरी विभूषे।